गणाढ्यमपत्यमापुः तं पूर्णसद्गुणतनं करुणामृताब्धिं नारायणं कुलपतिं शरणं प्रपद्ये। सर्वेऽपि सुखिनः सन्तु, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, सर्वे सुगुणशालिनः। श्रीगुरुभ्यो नमः। संस्कृत भाषायां किञ्चित् वदामि। भारतदेशतः अनेके नायकाः आगताः, अतः सर्वेषां ज्ञानार्थं सरलसंस्कृतभाषायां वदामः। संस्कृतं सरलं, सुन्दरं, सुलभं, न तु कष्टं, न हि क्लिष्टं, भयं नास्ति। संस्कृतभाषा सर्वभाषाणां मूलं, सर्वभाषाणां माता जननी संस्कृतम्। अत्र हिंदी भाषा, कन्नड़ भाषा, मलयाळ भाषा, अनेक भाषा जनाः सन्ति। अतः मातृभाषायां संस्कृत भाषायां स्वल्पं कथ्यते। वस्तुतः भारतीय भाषाणां माता संस्कृतम्। हिंदी भाषायाः, कन्नड़ भाषायाः, तेलुगु भाषायाः सर्वभाषाणां मूलं संस्कृतम्। न केवलं भारतीय भाषाणां, परन्तु आङ्ग्लभाषायामपि संस्कृतभाषायाः प्रभावः वर्तते। संस्कृतभाषायाः फादर, संस्कृतभाषायाः पिता, आङ्ग्लभाषायां फादर, माता मदर, भ्राता ब्रदर, स्वसा सिस्टर, सूनु सन। समग्रं आङ्ग्लकुटुम्बं संस्कृतभाषया प्रभावितं वर्तते। अतः संस्कृतभाषा विश्वभाषा। विश्वशान्तिसम्मेलन सन्दर्भे सरल संस्कृतभाषायां, सुलभ संस्कृतभाषायां स्वल्पं वदामः। सर्वधर्म सम्मेलनं मंगलनगर्यां वर्तते। मंगलूरु शब्दस्य अर्थः मंगलनगरी इति। मंगलनगरी अस्मिन् दिवसे सार्थका वर्तते। सर्वधर्म सम्मेलनं यदा भवति सर्वमंगलं भवति। यदि झगड़ा भवति, युद्धं भवति, अमंगलं भवति। अतः मंगलूरु नगरं सर्वधर्म सौहार्द सम्मेलनेन मंगलनगरम् इति, मंगलापुर इति सार्थकम् इति भावयामः। अत्र मुस्लिम जनाः, हिंदू जनाः, क्रिश्चियन जनाः सर्वे अपि शांति संदेशार्थम् आगताः। सर्वधर्माणां मूलं शान्तिः। वेदमन्त्र उच्चारण प्रारंभे शांति मंत्रः, अन्ते अपि शान्तिः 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 इति शान्ति मंत्रः वर्तते। शान्तिः जीवनस्य परमम् उद्देशः। भगवद्गीतायां श्रीकृष्णः शान्ति उपदेशं कृतवान्। स शान्तिमाप्नोति न कामकामी। यदि स्वार्थं वर्तते शान्तिः नास्ति। यदि निस्वार्थं वर्तते शान्तिः भवति। अतः शान्तेः मूलं निस्वार्थं। युद्धस्य मूलं स्वार्थं। युद्धस्य मूलं द्वेषः। यदि द्वेषः प्रवृद्धः भवति अन्ते युद्धं भवति।
यदि प्रीतिः प्रवृद्धा भवति शान्तिः भवति। अतः शान्त्यर्थं द्वेषस्य निराकरणं कर्तव्यम्। इदानीं स्वार्थिनः द्वेषोत्पादनेन स्वार्थं प्राप्नुवन्ति। तादृश द्वेषोत्पादनस्य निरासार्थं प्रीति उत्पादनम् आवश्यकम्। यदि प्रीतिः वर्तते द्वेषः नास्ति। अतः सर्वदा यदि प्रीतिः वर्तते तदानीं कोमुयुद्धं न भवति। यदि मुस्लिं नायकाः हिंदू नायकाः प्रीत्या वर्तन्ते, मुस्लिं जनाः हिंदू जनाः तदानीं द्वेषं कर्तुं न शक्यते। अतः यदि नायकाः सौहार्दं प्रदर्शयन्ति तत्र अनुसारिणां प्रीतिः भवति। तदर्थम् एतादृश सौहार्द सम्मेलनं, सर्वधर्म सौहार्द सम्मेलनं, शांति सम्मेलनं बहु आवश्यकम्। द्वेषः स्वभावतः भवति, प्रीतिः स्वभावतः न भवति। प्रीतेः उत्पादनं कर्तव्यम्। एतादृश सम्मेलनेन यदि प्रीतिः उत्पादिता भवति सर्वत्र अभिवृद्धिः भवति। अभिवृद्धेः मूलं शान्तिः। यदि अशान्तिः वर्तते अभिवृद्धिः न भवति। यदि सर्वदा युद्धं भवति अभिवृद्धिः न भवति। अतः अभिवृद्धेः मूलं शान्तिः।